ॐ सहस्रशीर्षं देवं विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं पदम् विश्वतः परमान्नित्यं विश्वन्नारायणगुंहरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतकुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वन्नारायणः परः नारायणपरो नारायणः परः यच्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययम् कविकुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रदे काशकम् अधो नित्यावितस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलम् भाजे विश्वस्यायतनम् महद् सन्ततकम् शिलाभिस्तुलम् बत्या कोशसन्निभम् तस्यान्ते सुशिरकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाह रमजरः कविः तिर्यगोर्ध्वमदः सन्दता सन्तापयति स्मन्देहमापादतलमस्तकः तस्य मध्ये वह्नि शिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यद नीवारशोकवत्तन्वीपीताभास्वत्यणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्रः ओ अं ओ अं ओ अंददात्मा ओ अन्तः सत्यं हो ओ अन्तत् पुरो नमः अन्तश्चरति भूते सुखायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवःसु वरो